नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणाः प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वा निजछन्दा गुंसि नारायणे देवसमुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यो च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ॐ मित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेति उपरिष्टात् ॐ इत्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषङ्गौपत्यं ततो मृतत्वमश्नुते इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकधा समभरत्तते तदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदितावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकन्नारायणं कारणरूपमकारपरब्रह्मोत् एतत् सर्वशिरो योधीते प्रातरधियानो रात्रिकृतं पापन्नाशयति सायमधियानो दिवसकृतं पापन्नाशयति माध्यन्दिनमादित्याभिमुखो धियानः पञ्चपातकोपपातका आत्ममुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत्। ॐ शान्ति शान्ति शान्तिः।